जय श्रीराम अंडी अंदर की गीता जयंती शुभाकांक्षलु गीता जयंती सदर्भंगा भगवद्गीता रेंडव अध्याय सांख्य योगलोनी 72 श्लोकालनु मरोक 2 श्लोकालनु मोत्तं 74 श्लोकालनु 74 मंदी इप्पुडु पारायण चेस्तारु। गीतलो 18वा अध्यायंलो श्रीकृष्ण परमात्मा श्रद्धावान अनसूयश्च श्रुणुयादपि योनरः सोपि मुक्त सुभान लोकान प्राप्नुयात् पुण्यकर्मणाम अनि चेप्पारु। श्रद्धतो असूय लेकुंडा ई गीतनु केवलं विन्नप्पटिकी कूडा ఆ మానవుడు పుణ్యాత్ములకు లభించే పుణ్యలోకాలను పొందుతాడు అని చెప్పారు। అటువంటి సాక్షాత్తు శ్రీకృష్ణ పరమాత్మ చెప్పిన ఈ గీతను ఇప్పుడు మనమందరం విందాం। జై శ్రీరామ్। ఓం పార్థాయ ప్రతిబోధితాం భగవతా నారాయణేన స్వయం व्यासेन ग्रथितां पुराण मुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनीं अम्बत्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं नमोस्तु ते व्यास विशाल बुद्धे फुल्लारविन्दायतपत्रनेत्रा त्वया भारत तैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वंदे परमानन्दमाधवम्। ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तदा कृपया विष्टं अश्रुपूर्णाकुलेक्षणं विशीदन्तमिदं वाक्यं उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यतुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यं मास्मगमपाथा नैतत्वायुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोतिष्ठ परन्तपा। अर्जुन उवाच कदं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभि प्रतियोत्स्यामि पूजार्हवरिसूदन। गुरुणः त्वा हि महानुभावां श्रेयो भोक्तुं वैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयः यद्वाचयेमयति वा नो जयेयुः ज्ञानेव हत्वा न जिजीविषामः एव स्थिताः प्रमुखे धातराष्ट्राः। तात्पन्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं स्यादिमां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नवृद्धम् राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः नयोस्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये
विशीदन्तमिदं वचः श्रीभगवानुवाच असोच्यानन्वसोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूनगतासूंश्च नानुशोचन्ति पण्डिताः नत्वेवाहुं जातु नासं नत्वं मे जनाधिपाः न चैव न भविष्यामः सर्वे वयं मतः परम् देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेया शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत यं हि न व्यदयं चेते पुरुषं पुरुषश्शव समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशित तद्विद्धि येन सर्वमिदं ततं विनाशमं व्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरणः अनाशिनो प्रमेयस्य तस्माद्युद्युस्व भारत या येनं वेत्ति हन्तारं यच्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्य सहस्रतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेनमजमव्ययं कथं स पुरुषः पार्थ कङ्घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो वराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देवी नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयं व्यापः न शोषयति मारुतः अध्येद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अध चैनं नित्यजातं नित्यं वामन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्दे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि समध्यानि भारत अव्यक्तानि धनानि वा तत्र का परिदेवना आश्चर्यवत् पश्यति कच्चिदेनम्
आश्चर्यवद्वदति तदैव चान्यः आश्चर्यवच्चेनमन्यशृणोति श्रुत्वाप्येनं वेद न चैव कचित् देहे नित्यमवध्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धि युद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यद्दृश्चया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्ता लभन्ते युद्धमीदृशम् अदच्छेत्वमिमम् धर्म्यम् सङ्ग्रामम् न करिष्यसि ततः स्वधर्मम् कीर्तिम् च हित्वा पापमवाप्स्यसि अकीर्तिम् चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रहाद् परतम् मन्यन्ते त्वामहारदाः तेषाम् च त्वम् बहुमतः भूत्वा याससि लाघवम् अवाच्यवादान् च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यम् ततो दुःखकरम् नु किम् तो वा प्राप्यसे स्वर्गम् जित्वा वा भोक्षसे महिम् तस्माद्युक्तिश्च कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयो ततो युद्धाय युज्येष्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धम् प्रहास्यसि एहाभिक्रमणासोऽस्ते प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुसकार्यनन्ताश्च बुद्धयो व्यवसायिनाम् यामि माम् पुष्पिताम् वाचम् प्रवदन्त्यविपश्चितः वेदवादरताः पार्था नान्यदस्तीति वादिनः कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदाम् क्रियाविशेष बहुलाम् भोगैश्वर्यगतिम् प्रति भोगैश्वर्यप्रसक्तानाम् तया पहृतचेतसाम् व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्तः निर्योगक्षेम आत्मवान् यावानद्धमुदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विज्ञानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोस्वकर्मणि योगस्तः कुरु कर्माणि सङ्गम् त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते
दूरेण यवरं कर्म बुद्धियोगाद् धनंजय बुद्धौ शरणमन्विच्य कृपणाः फलहेतवः। बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतितरिषति तदा कन्तासि निर्वेदो श्रोतव्यस्य श्रुतस्य च। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि। अर्जुनो वाच सितप्रज्ञस्य का भाषा समाधिस्तस्य केशव सितधे किं प्रभाषेत किमासीत व्रजेत किम्। श्री भगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तः दोच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोगानीव सर्वसः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या विनिवर्तन्ते निराहारस्य देहिनः रसवश्चं रसोऽप्यस्य परं दृष्ट्वानि वर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाधीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत मत्परः वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते। क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंसात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवस्त्यर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिपर्यवतिष्ठते। नास्य बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च भावयुक्तस्य अन्ति अशान्तस्य कृतस्तुकम्। इन्द्रियाणां हि चरतं यन्मनो विधीयते तदस्य हरति प्रज्ञा वायुर्नावमिवाम्बसि। तस्माद्यस्य महाबाहो निगृहीतानि सर्वसः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। यानि स सर्वभूतानां तस्यां जागृत् संयमे यस्यां जाग्रति भूताने स निस पश्यतो मुनेः। आपूर्यमाणमचलप्रतिष्ठं स
समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामान् सर्वान् पुमां चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। येषा ब्राह्मी स्थितिः पार्था नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। हरिः ॐ। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ఇప్పటి వరకు మనం భగవద్గీత 2వ అధ్యాయం సాంఖ్యయోగాన్ని పారాయణ చేశాము. ఈ పారాయణ చేసిన వారిలో అనేక మంది భక్తులు, సంగీత విద్వాంసులు, సేవేధ్యేయముగా కలవారు, కళాకారులు ఉన్నారు. వీరందరూ ఈ యజ్ఞానికి సహకరించినందుకు వారందరికీ పేరు పేరున నా ధన్యవాదాలు తెలియజేస్తున్నాను. మన భగవద్గీత తెలుగు ఛానల్లో భగవద్గీత నేర్చుకోవాలనుకునే ఎవరైనా సరే ప్రతిరోజు 10 నిమిషాల్లో ఒక శ్లోకం నేర్చుకునేలా మేము ఈ వీడియోల్ని తయారు చేస్తున్నాము. మీరందరూ ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని అందరూ ఈ భగవద్గీత శ్లోకాలను ప్రతిరోజు నేర్చుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. జై శ్రీరామ్.